येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। भाष्यकारः तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयं षष्ठी विभक्ति प्रकरणे वयं स्मः। तत्र षष्ठीशेषे इति सूत्रं मया आरब्धम्। तत्र षष्ठीशेषे इत्यत्र कारक प्रातिपदिकार्थव्यतिरिक्तः स्वस्वामि भावादि संबंधः शेषः तत्र षष्ठी स्यात् इति तत्र अस्माभिः दृष्टम्। ततः वयम् अग्रे गच्छामः। इदानीं षष्ठीशेषे इति अस्ति। तत्र एकक्षणम्। षष्ठीशेषे इति कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामि भावादि संबंधः शेषः इति अस्ति। तत्र षष्ठी स्यात्। एतस्मिन् विषये मया विवरणं कृतं ह्यः। तत्र एवमस्ति, स्वस्वामि भावादि संबंधः इति उक्तं। तत्र विषयद्वयं शेषः इत्यस्य उक्तादन्यः शेषः, तस्मिन् विषये मया प्रतिपादितं कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामि भावादि संबंधः। तत्र स्वस्वामि भावादि संबंधः भवति, अवयव अवयवि संबंधः भवति, जन्य जनक भाव संबंधः भवति, प्रकृति विकृति भाव संबंधः भवति। एतत् सर्वमस्ति। यथा तत्र उदाहरणाय बहूनि उदाहरणानि अग्रे भवन्ति। राज्ञः पुरुषः इति अस्ति। राज्ञः पुरुषः इति एकम् उदाहरणमस्ति। एतत् मया ह्यः विवृतमस्ति, भवन्तः स्मरन्ति। पश्यतु, अत्र कारक प्रातिपदिकार्थव्यतिरिक्तः एतदुक्तं। तत्र एतद्विवरणमपि मया कृतं ह्यः। कथम् एषः अर्थः लब्धः, तत्र एकवारं पुनः पठामः। कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामि भावादि संबंधः शेषः तत्र षष्ठी स्यात्। अयं भावः शेषः नाम उक्तादन्यः शेषः। कानि तर्हि उक्तानि? कर्म कर्तृकरण संप्रदान अपादानाधिकरणानि उक्तानि प्रातिपदिकार्थं च उक्तः। पुनः किं तत्र कथम् एषः अर्थः लब्धः? षष्ठीशेषे इति सूत्रात् पूर्वं कर्मणि द्वितीया इत्यारभ्य प्रातिपदिकार्थलिंग परिमाणवचन मात्रे प्रथमा इत्यन्तं षट्कारकाणि प्रातिपदिकार्थं च अष्टाध्याय्यां पूर्वम् उक्तः। अतः शेषो नाम उक्तादन्यः। उक्तादन्यः कस्तर्हि? एतेभ्यः षड्भ्यः कारकेभ्यः प्रातिपदिकार्थः च अतिरिक्तः अस्ति इति चेत् स्वस्वामि भावः, जन्यजनक भावः, अवयव अवयवि भावः इत्यादयः। एवं च कर्मादिकारकेषु द्वितीयादयः प्रवर्तन्ते। प्रातिपदिकार्थे च प्रथमा भवति। स्वस्वामि भावादि संबंधे षष्ठी स्यात् इति पर्यवसन्नः अर्थः। यथा राज्ञः पुरुषः। इतः वयं पश्यामः अग्रे। राज्ञः पुरुषः इति अस्ति। राज्ञः पुरुषः इत्यत्र कः आशयः इति पश्यतु। तत्र राजसंबंधी पुरुषः इति राज्ञः पुरुषः इत्यस्य अर्थः। अत्र कथं भवति? एतादृशे अर्थे राजा विशेषणं भवति। एतादृशे अर्थे राजा विशेषणं भवति। राज्ञः पुरुषः इति अस्ति। अतः सः अप्रधानमस्ति। अत्र अस्मिन् वाक्ये राजा इति अप्रधानमस्ति, पुरुषः इति प्रधानमस्ति। तत्र पुरुषः विशेष्यः, पुरुषः विशेष्यः तत्र, अतः सः प्रधानम् इति भवति। अत्र अप्रधानात् राज्ञः षष्ठी प्रकृतसूत्रेण इति, अप्रधानात् राज्ञः षष्ठी प्रकृतसूत्रेण इति तत्र राजनिरूपित
सेवकत्वसम्बन्धवान् पुरुषः इति शाब्दबोधः भवति। तत्र एवं शाब्दबोधप्रकारः तत्र राजनिरूपित सेवकत्वसम्बन्धवान् पुरुषः इति तत्र शाब्दबोधः भवति। तत्र एवं अन्य दशरथस्य पुत्रः इति अस्ति। दशरथस्य पुत्रः इति तत्र जन्यजनकभावसम्बन्धः अस्ति। जन्यजनकभावसम्बन्धः अस्ति तत्र दशरथस्य पुत्रः इति। प्रथमम् उदाहरणं तत्र किमासीत्? स्वस्वामिभावादिसम्बन्धः अस्ति। अत्र पश्यामः, अस्य अर्थः दशरथसम्बन्धी पुत्रः इति सम्बन्धार्थः एव अत्र। अत्रापि एतादृशे अर्थे दशरथः तु अप्रधानं भवति, तस्य पुत्रः इति तत्रैव क्रियया सह अन्वयः भवति खलु, तस्मात् तत् प्रधानं भवति। अप्रधानात् दशरथात् षष्ठी प्रकृतसूत्रेण इति दशरथस्य पुत्रः इति। तत्रापि एवमेव अर्थः भवति, दशरथ निरूपित अपत्यत्वसम्बन्धवान् पुत्रः इति शाब्दबोधः। तत्र सम्बन्धं दर्शयति, तत्र अपत्यसम्बन्धः। अपत्यसम्बन्धः इत्युक्ते जन्यजनकभावः इत्यर्थः। जन्यजनकभावः इति पितुः पुत्रः इत्यादि इत्यादि तत्र तत्र पश्यतु, वृक्षस्य पर्णम् इति अस्ति। वृक्षस्य पर्णम् इत्यत्र किं भवति? वृक्षस्य पर्णम् अवयव अवयविभावसम्बन्धः। अवयव अवयविभावसम्बन्धः अस्य अर्थः वृक्षसम्बन्धी पर्णमिति। एतादृशे अर्थे वृक्षः अप्रधानं, पर्णं प्रधानम्। अप्रधानाद् वृक्षात् षष्ठी प्रकृतसूत्रेण वृक्षनिरूपित अवयवत्वसम्बन्धवत् पर्णम् इति शब्दबोधः। अत्र कः सम्बन्धः अस्ति? अवयव अवयविभावसम्बन्धः इति अत्र भवति। सर्वत्र सम्बन्धः एव विषयः। अनन्तरं पुनः अस्ति, तत्र पश्यतु, देवदत्तः मातुः स्मरति। एतद् वयम् अनन्तरं पश्यामः एतस्मिन् विषये, कारणं तत्र भिन्नं सूत्रमपि अस्ति तस्य कृते, तदनन्तरं पश्यामः। अत्र पश्यतु, इदानीम् अत्र कानिचन उदाहरणानि दत्तानि सन्ति। एवमस्ति, अत्रत्य उदाहरणानि वयं पश्यामः। तत्र एवमस्ति, स्वस्वामिभावादिसम्बन्धः शेषः। तत्र राज्ञः पुरुषः इति विवरणं मया तत्र प्रतिपादितं। तत्र राजपुरुषः इति भवति। तत्र तस्य विवरणं सिद्धान्तकौमुद्यां मध्ये अस्ति। बालमनोरमायां राज्ञः पुरुषः इत्यत्र स्वस्वामिभावरूपविशेषत्मना सम्बन्धत्व इति तत्र विवरणं, सम्बन्धषष्ट्यर्थः इति विवरणमस्ति। एतद् मया अहं सरलवाक्यैः अहं पूर्वं प्रतिपादितवान्। वयम् अग्रे गच्छामः। तत्र कश्चन विषयः अस्ति, यत् सम्बन्धमात्रविवक्षायाम् इति उक्तं। सम्बन्धमात्रविवक्षायाम् इति उक्त्वा अग्रिमम् एकं वाक्यं महत्त्वपूर्णमस्ति, कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव इति एकः विषयः। तत्र किमस्ति? कर्मादीनामपि, कर्मादिकारकाणामपि, तदेव कर्मादीनामपि। कर्मादीनामपि इत्युक्ते तत्र कर्मादिकारकाणामपि कर्मत्वकर्तृत्वादीनामपि सम्बन्धत्वसामान्यात्मना विवक्षायां षष्ठी एव, न तु कारकविभक्तयः इत्यर्थः। तत्र पश्यतु, नियमः एवमस्ति, विवक्षातः कारकाणि भवन्ति इति। तत्तु वयम् आदितः वदामः। यदि कोऽपि कर्मकारकस्य स्थाने अथवा कर्तृकारकस्य स्थाने तस्य कर्मकारकविवक्षा नास्ति, कर्तृकारकविवक्षा नास्ति, केवलं सम्बन्धमात्रविवक्षा अस्ति चेत् तत्र कारकार्थेपि किं भवति? षष्ठी विभक्ति भवति इत्यर्थः। तत्र तदेव कर्मत्वकर्तृत्वादीनामपि सम्बन्धत्वसामान्यात्मना विवक्षायां षष्ठी एव, न तु कारकविभक्तयः इत्यर्थः। तत्र सम्बन्धमात्रविवक्षायां षष्ठी भवति इत्यर्थः। कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठी एव इति उक्तं। कर्मादिकारकेष्वपि सम्बन्धमात्रविवक्षा यदा भवति तत्र षष्ठी विभक्ति भवति। वक्ता तत्र किं वक्तुं नेच्छति? सः न ईप्सिततमत्वं तस्य उद्देशः, न तु साधकतमत्वं तस्य विवक्षा,
न तु अपादानं विश्लेषः तस्य विवक्षा इति तत्र एतद् वक्तुं सः न इच्छति अथवा तस्य विवक्षा नास्ति। न तु न तु न तु ईप्सिततमत्वं न तु साधनत्वम् अन्यथा विश्लेषत्वम् अन्यथा सम्प्रदानत्वं यस्य कस्यापि तस्य अभीष्टता नास्ति तर्हि तत्र किं भवति तत्र केवलं सम्बन्धमात्रविवक्षायां तत्र षष्ठी भवति द्वितीयादिविभक्तयः न भवन्ति इति। तस्मादेव कुत्रचित् यदा षष्ठी विभक्ति कारकषष्ठी इत्यपि उच्यते तदेव आरम्भे वयम् उक्तवन्तः यदा यदा वयम् उक्तवन्तः सम्बन्धसामान्यविवक्षायां षष्ठी भवत्येव परन्तु कुत्रचित् कारकार्थेपि षष्ठी विभक्ति भवति इति कारकषष्ठी इति। कर्तृकर्मणोः कृति इत्यादिषु वयम् अग्रे वयं तस्मिन् विषये अधिकं पश्यामः। तत्र तत्र इतोपि विवरणम् अग्रे भिन्नभिन्नसूत्रैः तत्र क्रियते तस्मिन् समये वयं पश्यामः। अत्र कानिचन उदाहरणानि दत्तानि सन्ति। एतानि उदाहरणानि अत्र किमस्ति कर्मत्वादिकारकाणाम् अविवक्षायां सम्बन्धमात्रविवक्षायां षष्ठी विभक्तेः एतानि उदाहरणानि सन्ति। तद् एकैकम् उदाहरणं वयं तत्र द्रष्टुं शक्नुमः। तत्र प्रथमम् उदाहरणमस्ति सतां गतम् इति उदाहरणं। पश्यतु सतां गतम् इत्युक्ते सज्जनानां गमनम् इत्यर्थः। सतां गतम् इति सतां गतम् इति अस्ति तत्र। पश्यतु भावार्थे तप्रत्ययः अस्ति। सतां गतं सत्सम्बन्धी गमनम् इत्यर्थः। सत्सम्बन्धी गमनम् इति सज्जनानां सत्सम्बन्धी सज्जनसम्बन्धी गमनम् इत्यत्र अर्थः। गतम् इति कर्मणि प्रयोगः। अत्र वस्तुतः सज्जनाः तत्र सज्जनः कर्ता अस्ति। गमनम् इति व्यापारः अस्ति। गमनव्यापारे व्यापाराश्रयः तु अपेक्षितः एव। अत्र व्यापाराश्रयः अस्ति सज्जनः परन्तु कर्तृविवक्षा नास्ति। कर्तृविवक्षा नास्ति तत्र। कर्तृविवक्षा नास्ति इति कृत्वा तत्र किं भवति वस्तुतः किं वक्तव्यमस्ति सद्भिः गतम् इति वक्तव्यमस्ति। सद्भिः गतम् इति भवति कारणं गमनक्रिया तत्र गमनव्यापारः तस्य व्यापारस्य आश्रयः अत्र सज्जनः। व्यापाराश्रयः कः भवति व्यापाराश्रयः तत्र किं कः भवति व्यापारस्य आश्रयः सज्जनाः बहुवचनं स्वीकुर्वन्तु सज्जनः वा सज्जनाः वा। तर्हि व्यापाराश्रयः सज्जनः अस्ति चेत् कर्तृकरणयोस्तृतीया इति तत्र स्वतन्त्रः कर्ता इति सूत्रेण तत्र कर्ता भवति अनन्तरं कर्तृकरणयोस्तृतीया इति सूत्रेण तत्र तृतीया विभक्ति भवितुम् अर्हति। किमर्थं तत्र तृतीया विभक्ति भवति तत्र गतम् इति कर्मणि प्रयोगः अस्ति इति कृत्वा कर्ता तृतीया विभक्ति भवति। तत्र अनुक्तमस्ति खलु अनभिहिते कर्तरि तृतीया स्यात् तर्हि तत्र तृतीया विभक्ति भवति। तर्हि सद्भिः गतम् अथवा सता गतम् इति वक्तव्यमस्ति परन्तु तत्र तथा नास्ति। अत्र किं दत्तमस्ति सतां गतम् इति षष्ठी बहुवचनं तत्र दत्तमस्ति। एतस्य आशयः तत्र किमस्ति कर्तृविवक्षा नास्ति। यदि कर्तृविवक्षा नास्ति इति कृत्वा तत्र किं भवति सतां गतम् इति सम्बन्धमात्रविवक्षायां सतां गतम् इति तर्हि तस्य आशयः किं भवति सत्सम्बन्धी गमनम् इत्यर्थः। यदि कर्तृविवक्षा भवति इति चिन्तयतु कर्तृविषये यदि तस्य विवक्षा भवति चेत् तत्र कथं भवति तत्र सद्भिः गतम् इति भवति खलु। एवं भवति सद्भिः गतम् इति तत्र भवति सद्भिः गतम् इति भवति। अत्र कर्तृविवक्षा अस्ति। कर्तृविवक्षा नास्ति चेत् केवलं सम्बन्धसामान्यविवक्षा तर्हि तत्र एवं भवति सतां गतम् इति भवति। पश्यतु एषः भेदः। प्रथमम् उदाहरणे कर्तृविवक्षा अस्ति द्वितीयवाक्ये कर्तृविवक्षा नास्ति सम्बन्धसामान्यविवक्षा अस्ति सामान्यसम्बन्धविवक्षा अस्ति। तद् विवक्षाधारेण अयं विषयः भवति इति प्रथमम् उदाहरणं। तत्र सतां गतम् इति तस्य आशयः एवमस्ति
सत्सम्बन्धी गमनम् इत्यर्थः। तत्र पुनः अत्र वस्तुतः एकः प्रश्नः अस्ति। अत्र कृत्प्रत्ययस्य योगे तत्र षष्ठी भवति खलु इति प्रश्नः अस्ति। तत्र कथमिति तस्मिन् विषये अहं न लोकाव्यनिष्ठा खलर्थतॄणाम् इति सूत्रसन्दर्भे एतस्मिन् विषये अधिकं विवरणं करिष्यामि। तदा तत्सूत्रं वयं पठामः, तदा एतस्य किञ्चित् एतस्य वाक्यस्य उत्तरं वयं तत्र प्राप्नुमः इति कृत्वा वयम् अग्रे गच्छामः। न लोकाव्यनिष्ठा खलर्थतॄणाम् इति सूत्रम् अग्रे भविष्यति। तस्मिन् सन्दर्भे एतस्य विषये अधिकविवरणं करिष्यामि। अपरम् उदाहरणमस्ति सर्पिषो जानीते इति अस्ति। तत्र एतानि उदाहरणानि इतोपि अग्रे प्रतिपदविधानरूपेण तत्र उक्तमस्ति। प्रतिपदविधानमस्ति अर्थात् एकैकं पदं स्वीकृत्य तत्र सूत्राणि सन्ति अग्रे। तत्र किमस्ति ज्ञो अविदर्थस्य करणे अधीगर्थदेशां कर्मणि कृञः प्रतियज्ञे इत्यादि उदाहरणानि सूत्राणि अग्रे अग्रे सूत्राणि सन्ति। तत्र प्रतिपदविधानेन कः लाभः इति तत्र प्रतिपाद्यते। षष्ठीविभक्तिप्रकरणमिति किञ्चित् दीर्घमस्ति, अनन्तरं किञ्चित् गहनमपि अस्ति, कारणं तत्र किञ्चित् अधिकमस्ति। पश्यामः। सर्पिषो जानीते इति उदाहरणमस्ति। पश्यतु, सर्पिषो जानीते इत्यत्र ज्ञाधातुः अस्ति। ज्ञाधातोः मूलतः अर्थः कः अस्ति? ज्ञाधातोः ज्ञाने इत्यर्थः भवति। तत्र ज्ञाधातोः ज्ञानार्थे तस्य प्रयोगः भवति। अर्थात् विदज्ञाने इति ज्ञानार्थके ज्ञाधातोः प्रयोगः भवति। परन्तु अत्र ज्ञाधातोः प्रयोगः जानीते इत्युक्ते तत्र ज्ञानार्थकप्रयोगः नास्ति। अत्र सर्पिषो जानेति यदि एक किं वदामः, तदेक एक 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 भाषायाः एक विशिष्टप्रयोगः एषः। विशिष्टः प्रयोगः। कीदृशप्रयोगः? सर्पी नाम भवन्तः जानन्ति घृतम् इत्यर्थः। सर्पिषो जानीते इत्युक्ते तत्र आशयः अर्थः, यदा कोऽपि यदा वयम् एतत् सामान्यं पश्यामः, यदा कोऽपि भवति गृहमागच्छति चेत् वयं पृच्छामः, हे भवान् किञ्चित् अल्पाहारं करोति वा? तर्हि सामान्यतः अधिकरुचिः नास्ति चेत् सामान्यं किं वदति? अरे मास्तु, मम इदानीम् आवश्यकं नास्ति इति वदति। तर्हि वयं वदामः, किञ्चित् बलेन आग्रहेण वदामः, न महोदय, इदानीं कृत उष्ण इडली अस्ति इति वदति, उत्तमसाम्बार् अपि अस्ति इति वदति। ओ अच्छा, एवं वा, अस्ति वा, एवम् उष्णं, तर्हि अहं द्वयं खादामि इति सः वदति। पश्यतु, तर्हि तत्र कश्चन विशेषप्रवृत्तिः अस्ति। तत्र यदा एवं वदति, एवं कुत्रापि भवति। अत्र अहं तु दाक्षिणात्यः इति दक्षिणस्य उक्तवान्। अत्र चेत् पुरण्पोळि अपि अस्ति, तर्हि ओ अच्छा, पुरण्पोळि अस्ति वा, तर्हि अहं किञ्चित् खादामि इति। केचन उक्तवन्तः, अरे भोजने घृतमपि अस्ति, ओ एवं वा, तर्हि अहमपि किञ्चित् खादामि इत्यादि एवं प्रयोगः भवति। तत्र सर्पिषो जानीते इत्यस्य सः आशयः। इत्युक्ते तत्र करणत्वविवक्षा अस्ति। करणत्वविवक्षां सर्पिषा उपायेन प्रवर्तते इत्यर्थः इति एकः आशयः। अपरः आशयः एवमपि अस्ति, सर्पिषा उपायेन प्रवर्तते इत्यत्र एवमस्ति। तत्र मुख्यतः एष एव अर्थः। घृतमस्ति इति कारणेन हेतुः अस्ति, तत् वस्तुतः हेतुः अस्ति अथवा करणमस्ति। तत्र तस्य तदस्ति इति कृत्वा सर्पिषा उपायेन प्रवर्तते इति तस्य वाक्यस्य आशयः। तर्हि सर्पिषः इति षष्ठी अस्ति, मूलतः सः करणत्वमस्ति। करणत्वं वा भवतु, हेतुः वा भवतु, करणं वा भवतु, उभयदापि तद् भवितुमर्हति। अर्थात् घृतमस्ति इति हेतुना किञ्चित् भोजनार्थं प्रवर्तते इत्यर्थः भवति। हेतुतृतीया अपि तत्र भवितुमर्हति, अन्यथा करणतृतीया अपि तत्र भवितुमर्हति। तस्य आशयः एवं। परन्तु अत्र उभयोरपि विवक्षा नास्ति, न करणविवक्षा अस्ति, किमपि नास्ति। तत्र केवलं सम्बन्धसामान्यविवक्षायां तत्र षष्ठी विभक्ति अस्ति। तत्र सर्पिषा इति मूलतः तृतीया विभक्तौ करणीयं। यदि हेतु इति स्वीकरोति चेदपि तृतीया भवति, हेतुतृतीया। करणमिति स्वीकरोति चेदपि तृतीया भवति, कर्तृकरणयोस्तृतीया। परन्तु अत्र कारकविवक्षा नास्ति, कारकस्य विवक्षा नास्ति। विवक्षा नास्ति इति कृत्वा तत्र किं भवति? सम्बन्धसामान्यविवक्षायां
तत्र षष्ठी विभक्ति भवति। तदेव तत्र पश्यतु, करणत्वस्य करणत्वस्य सम्बन्धत्वविवक्षायां तु षष्ठी इति अस्ति। तत्र करणकारकस्य विवक्षा नास्ति, करणकारकस्य अविवक्षा, तस्मिन् स्थाने सम्बन्धत्व विवक्षा, तस्मात् षष्ठी विभक्ति। तत्र तस्य आशयः दत्तः, पश्यतु, कर्त्राश्रिता सर्पिसम्बन्धिनी प्रवृत्तिरिति बोधः इति। कर्त्राश्रिता सर्पिसम्बन्धिनी प्रवृत्तिः इति, कर्तृद्वारा तत्र किं भवति, सर्पसम्बन्धी प्रवृत्ति इत्यर्थः। तत्र केवलं करणविवक्षा नास्ति, तत्र द्वयोः भावः भिन्नः। सर्पिषा जानीते इत्यस्य भिन्नः भावः, सर्पिषः जानीते इति भिन्नः भावः। प्रथमं तु करणार्थः अस्ति, सर्पिष् कारणेन तत्र प्रवृत्तः भवति, सर्पिषा उपायेन प्रवर्तते इति भवति। द्वितीयवाक्ये तु केवलं सर्पिसम्बन्धी इति अर्थः भवति इति, सर्पिसम्बन्धी प्रवृत्ति इति भिन्नः, सर्पिषा उपायेन प्रवर्तते इत्यस्य अर्थः भिन्नः। भावे भेदः अस्ति, तत्र उपस्थापनस्य भावे भेदः अस्ति इति आशयः। तृतीयम् उदाहरणमस्ति मातुः स्मरति इति उदाहरणं। तत्र वस्तुतः भवन्तः जानन्ति, स्मृधातोः स्मरणम् अर्थः, तस्य फलाश्रयः अस्ति माता। देवदत्तः मातरं स्मरति इति भवति, मातरं स्मरति इति भवति। परन्तु तत्र तादृश ईप्सिततमविवक्षा नास्ति, मातृसम्बन्धी स्मरणम् इत्येव अर्थः अस्ति। मातुः स्मरति इत्यस्य आशयः एवमस्ति, मातृसम्बन्धी, कर्मत्वविवक्षा नास्ति। कर्मत्वविवक्षायां तु किं भवति, मातरं स्मरति इति वाक्यं भवति, मातरं स्मरति इति वाक्यं भवति। अत्र किमस्ति, कर्मत्वस्य शेषत्वविवक्षायां तु, सम्बन्धसामान्यविवक्षायां तु देवदत्तकर्तृक मातृसम्बन्धी स्मरणम् इत्यर्थः। भावः भिन्नः, मातृसम्बन्धी स्मरणम् इति। यदा कुत्रचित् एकः गतः, तत्र भोजनं कर्तुम् उपविष्टः, भोजनकरणकाले तस्य कदाचित् भोजने माता यदा भोजनं कृत्वा ददाति तादृशरुचिः सः तत्र अनुभूतवान् स्यात्, तर्हि तत्र मातृसम्बन्धी स्मरणं भवति तस्य, तदा मातुः स्मरति इति, मातृसम्बन्धी स्मरणम् इत्यर्थः। तत्र ईप्सिततमत्वं नास्ति, केवलं सम्बन्धमात्रविवक्षा अस्ति। तदेव तत्र कर्मत्वस्य शेषत्वविवक्षायां तु देवदत्तकर्तृक मातृसम्बन्धी स्मरणम् इत्यर्थः तत्र इति अस्ति। एवमेव अन्यदेकम् उदाहरणं, येथोदकस्य उपस्कुरुते इति, इतोपि एकं वाक्यं। येथः, एथस् इति शब्दः, एथस् इत्युक्ते तत्र तदा उभयतापि तस्य विवरणं कर्तुं शक्यते। एथ उदकस्यापि अस्ति, एथ दकस्यापि अस्ति इति एथस् इति अस्ति। तत्र एतस्मिन् विषये अग्रे इतोपि प्रतिपादनमस्ति, तस्य कृते विशेषसूत्रमपि अग्रे अस्ति। तत्र दक इति जलम् इत्यर्थः, एथस् इत्युक्ते इन्धनम् इत्यर्थः। एथस् शब्दः अकारान्तः पुल्लिङ्गः, कारके इति सूत्रे एधाः पक्ष्यन्ते इति भाष्यप्रयोगात्। तत्र अकारान्तपुल्लिङ्गरूपेणापि एतस्य प्रयोगः अस्ति। मूलतः सकारान्तशब्दः इति तु प्रसिद्धमस्ति एतस् इति, परन्तु भाष्ये एधाः पक्ष्यन्ते इत्यपि प्रयोगः अस्ति। तस्मात् एधशब्दः अकारान्तः पुल्लिङ्गः अत्र स्वीकर्तव्यः। एधाश्च उदगानि च इति द्वन्द्वात् षष्ठी, एधोदगम् इति, एधाश्च उदगानि च इति द्वन्द्वात् षष्ठी। तत्र पश्यतु, यदा जलम् उष्णं कुर्मः, जलम् उष्णं कुर्मः चेत् तत्र किं भवति, यद् इन्धनं तस्य कृते उपयोगं करोति जल उष्णतायै, तस्य इन्धनस्य किञ्चित् गुणः तत्र जले भवति इति उच्यते। सामान्यमस्ति एतत्। पुरातनकाले यदा वयं ग्रामप्रदेशेषु स्नानाय जलम् उष्णं करोति चेत् तत्र यत् चुल्लिकायां बहिः स्थापयित्वा पर्णानि वा यत्किमपि यत् प्राप्नोति शुष्कं तत् स्थापयित्वा तत्र उष्णं करोति। तद् जलं भवन्तः तस्य स्मेल् कुर्वन्ति चेत् तज्जले तस्य गन्धः भवति, किञ्चित् ईषद्मात्र
धूमगन्धः वा भवतु, किञ्चित् कश्चन गुणभेदः तत्र भवत्येव। आयुर्वेदे अपि एवं केषाञ्चन रोगाणां परिहाराय एतादृशकाष्ठैः जलमुष्णं कृत्वा स्नानं करणीयम् इति तत्र आयुर्वेदग्रन्थेषु अपि दृश्यते। इत्युक्ते इन्धनं तत्र यत् काष्ठम् उपयुज्यते तस्य गुणाधानं कुत्र भवति? जले भवति इति सम्प्रदायः। तदेव उपस्कुरुते इत्यर्थः। उपस्कुरुते इत्युक्ते परिष्कुरुते इत्यर्थः। तत्र पश्यतु, कर्मत्वविवक्षायाम् एधो उदकं शोषणगन्धद्रव्याधानादिना परिष्कुरुते इत्यर्थः। एतस्मिन् विषये किञ्चित् वाक्यमस्ति, तत्र पश्यतु। कुत्रचित् आम् पश्यतु, एतद् वाक्यं पश्यतु, बालमनोरमायां दृष्टवान्। निम्बकरञ्जादि काष्ठविशेषप्रज्वलित अग्नितप्तोदकस्य गुणविशेषः वैद्यशास्त्रप्रसिद्धः इति अस्ति। अर्थात् मनोरमायां तत्र पश्यतु, वैद्यशास्त्रे आयुर्वेदे एतदस्ति, निम्बवृक्षस्य करञ्जवृक्षस्य काष्ठेन विशेषप्रज्वलित अग्नितप्त उदकस्य, तत्र तादृश काष्ठविशेषैः प्रज्वलितः अग्निः, तस्मात् तेन अग्निना तप्तोदकः तस्य गुणविशेषः भवति इति वैद्यशास्त्रे उच्यते। तादृशजलेन स्नानं करोति इत्यादिकं तत्र सामान्यतः वैद्यशास्त्रग्रन्थेषु उच्यते। तदेव एथः उदकस्य, तत्र किमस्ति, एथोदकस्य परिष्कुरुते इति तत्र एवमस्ति। एथः वस्तुतः अत्र कर्मत्वविवक्षा, एथः दगम् उपस्कुरुते इति आवश्यकम्। दगं परिष्करोति, दगम् इति उदकम्, एथः उदकं परिष्करोति अथवा उपस्कुरुते इति आवश्यकं। वस्तुतः जलं तत्र फलाश्रयः, उदकं फलाश्रयः, फलाश्रयः अस्ति इति कृत्वा कर्म भवति चेत् द्वितीया भवितुमर्हति, एथः दकम् उपस्कुरुते इति। परन्तु अत्र कर्मत्वविवक्षा नास्ति। कर्मत्वविवक्षायाः स्थाने सम्बन्धमात्रविवक्षायां तत्र किं भवति? एथः दकस्य उपस्कुरुते इति तत्र षष्ठी विभक्ति भवति। तस्मिन् विषये मनोरमायां तत्र शब्दविषये विवरणमस्ति। तत्र पश्यतु, एतस्य अर्थः कर्मत्वस्य शेषत्वविवक्षायां तु, अत्र शेषत्वविवक्षा इत्युक्ते सम्बन्धसामान्यविवक्षा, कर्मत्वस्य शेषत्वविवक्षायां तु एधोदकस्य एधोदकसम्बन्धी परिष्करणम् इति तस्य अर्थः इति बोधः। तत्र एतत् शब्दः सकारान्तोऽपि अस्ति, नपुंसकलिङ्गः। अपूर्वं मया उक्तम्, एधस् इत्यपि शब्दः अस्ति, तत्र एवमस्ति। अन्यत् सर्वं कोशः अस्ति, कोशविवरणमस्ति। यथैदांसि समिद्धोऽग्नि इत्यादि दर्शनात्। किमर्थं तत्र भगवद्गीतायां रैट्, यथैदांसि समिद्धोऽग्नि भस्मसात् कुरुते अर्जुन इति तत्र अस्ति खलु भगवद्गीतायां। तदेव तद्वाक्यं तत्र उदाहरणरूपेण नपुंसकलिङ्गे। तथा सति यदि नपुंसकलिङ्गं स्वीकरोति चेत् एथः दकस्येति छेदः। उदकशब्दसमावेशे एथ उदकस्य इत्यापत्तेः उदकशब्दपर्यायः दकशब्दोऽपि अस्ति। तत्र उदक इति किमर्थं नास्ति? दग इति अस्ति खलु, उदक इत्यर्थे दकशब्दः अपि अस्ति। उदकशब्दपर्यायः दकशब्दोऽपि अस्ति। भुवनम् अमृतं जीवनं स्यात् दगं च इति हलायुधकोशात्, हलायुधकोशे उक्तमस्ति। उदकम् अनन्तरं दगम् उभयमपि अस्ति। उदकम् इत्यपि जलपर्यायः, दगम् इत्यपि जलपर्यायः। तत्र हलायुधकोशस्य उदाहरणं दत्तमस्ति। तत्र पश्यतु, भुवनम् अमृतं जीवनं स्यात् दगम् इति अस्ति। इति दगम् इत्यस्य जलम् इत्यर्थः इति। एवं तस्य एधोदकस्य उपस्कुरुते इति तस्य विवरणमस्ति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। तत्र एतावदेव तस्य विवरणमस्ति, एधोदकस्य उपस्कुरुते इत्यस्य। इतोपि किमस्ति? भजे शम्भोश्चरणयोः इति अग्रिमम् उदाहरणं। भजे शम्भोश्चरणयोः, पश्यतु,
चरणौ भजे इति वस्तुतः इति तत्र किमस्ति भजनक्रियायाः तत्र किमस्ति शम्भोः चरणं तत्र अस्ति शम्भोः चरणे भजनं करोति इति अस्ति तत्रापि एवं पश्यतु तत्र का विवक्षा अस्ति इति भजे शम्भोश्चरणयोः इत्यत्र अत्र चरणयोः कर्मत्वविवक्षा चरणौ भजे इति वस्तुतः आवश्यकं कारणं तत्र भजनक्रिया भजनक्रियायाः फलाश्रयः शम्भोः चरणौ भजनक्रियायाः व्यापाराश्रयः कोऽपि वा भक्तः तत्र अत्र अत्र अहमस्मि भजे इति अस्ति खलु भजे इति अस्ति तस्मात् अहं शम्भोः चरणयोः भजे इति व्यापाराश्रयः अहं शम्भोः चरणौ फलाश्रयः अस्ति चेत् तत्र किं भवितुमर्हति कर्म कर्तुरीप्सितमं कर्म परन्तु कर्मविवक्षा अत्र नास्ति कर्मविवक्षायाः स्थाने शेषत्वविवक्षा अस्ति शेषत्वविवक्षा इत्युक्ते सम्बन्धसामान्यविवक्षा इत्यर्थः अत्र चरणयोः कर्मत्वस्य तत्र किं भवति शेषत्वविवक्षायां षष्ठी तर्हि कथमर्थः भवति शम्भुचरणसम्बन्धी भजनम् इत्यर्थः शम्भुचरणसम्बन्धी भजनम् इत्यर्थः तत्र एवमस्ति अर्थे भेदः भवति तत्र भजनम् इत्यर्थः भवति कृत्प्रयोग तत्र भजनसम्बन्धी भजनं शम्भुचरणसम्बन्धी भजनम् इत्यर्थः तर्हि अत्र सम्बन्धमात्रविवक्षा अस्ति यदि पूर्णरूपेण वयम् एतत् पश्यामः अर्थात् कर्मत्वविवक्षा यदि अस्ति इति चिन्तयतु कर्मत्वविवक्षा अस्ति इति चेत् अहं शम्भोः चरणौ भजे इति रूपं भवति अहं शम्भोः चरणौ भजे इति तत्र चरणौ इति द्वितीया द्विवचनं भवति तन्नास्ति अत्र तन्नास्ति इति कृत्वा अत्र एवम् अन्तिमम् उदाहरणं तत्र फलानां तृप्तः इति अत्रापि अत्र पश्यतु तृप्ति इति व्यापारः तृप्तेः कारणं किमस्ति तृप्तेः साधनमस्ति फलानि तर्हि फलानि अत्र कारणमस्ति तर्हि फलैः तृप्तः इति भवितुम् अर्हति फलैः तृप्तः कारणं साधनमस्ति चेत् साधकतमं करणम् अनन्तरं कर्तृकरणयोः तृतीया तर्हि फलैः तृप्तः इति भवति परन्तु तस्मिन् स्थाने करणत्वस्य विवक्षा नास्ति अत्रापि करणत्वस्य शेषत्वविवक्षायां तत्र किं भवति षष्ठी विभक्ति भवति आशयः फलसम्बन्धिनी तृप्तिरिति बोधः इति भवति एतावदस्ति एतस्य विवरणं पश्यतु अनन्तरम् एतस्य बहूनाम् इदानीं रिपीटेशन् भवति पृथक् प्रतिपदविधिः भवति एकैकशब्दं स्वीकृत्य विधिः अस्ति अग्रे तदं दर्शयामि अग्रे अत्र पश्यतु षष्ठीशेषे कारकप्रातिपदिकार्थव्यतिरिक्तः स्वस्वामिभावादिसम्बन्धः शेषः तत्र षष्ठी स्यात् राज्ञः पुरुषः कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठी एव सतां गतं सर्पिषो जानीते मातुः स्मरति एधोतकस्य उपस्कुरुते भजे शम्भोश्चरणयोः फलानां तृप्तः इति एतावन्ति उदाहरणानि तस्य सन्ति एतावद् वयं दृष्ट्वा इदानीं वयम् अग्रिमषष्टिविधायकसूत्राणि वयम् इदानीं पश्यामः तत्र अग्रिमं सूत्रमस्ति षष्ठी हेतुप्रयोगे इति सूत्रमस्ति षष्ठी हेतुप्रयोगे इति अग्रिमं सूत्रं द्विपदं सूत्रमस्ति षष्ठी हेतुप्रयोगे इति द्विपदं सूत्रं तत्र सूत्रसङ्ख्या
षष्ठी हेतु प्रयोगे तत्र एवमस्ति हेतोः हेतोः प्रयोगः हेतुप्रयोगः तस्मिन् इति हेतुप्रयोगे इति सप्तमी एकवचनम् हेतोः प्रयोगः हेतुप्रयोगः तस्मिन् हेतुप्रयोगे इति षष्ठी सप्तमी एकवचनम् तत्र पुनः षष्ठी इति प्रथमा एकवचनम् इति शब्दद्वयं हेतौ इति अनुवर्तते हेतौ इति सूत्रम् अत्र अनुवर्तते तर्हि हेतोः प्रयोगः हेतुशब्दस्य प्रयोगः इत्यर्थः हेतोः प्रयोगः इत्युक्ते अत्र अत्र शब्दार्थः शब्दमर्यादा अस्ति हेतुशब्दस्य प्रयोगे हेतुशब्दस्य प्रयोगं कृत्वा कमपि हेतुं दर्शयति अर्थात् तत्र वाक्ये हेतु इति शब्दस्य प्रयोगः भवति अनन्तरं रियलि हेतु भवति तत्र पश्यतु एतत् कथं भवति इत्युक्ते यदा अत्र पश्यामः वयम् उदाहरणेन किञ्चित् स्पष्टं भवति तत्र एकम् उदाहरणं दत्तमस्ति अन्नस्य हेतोः वसति इति अस्ति अन्नस्य हेतोः पश्यतु अन्नस्य हेतोः वसति इति एकं वाक्यम् अन्नस्य हेतोः वसति इति एकं वाक्यं तत्र पश्यतु अत्र हेतुशब्दस्य प्रयोगः अस्ति अन्नस्य हेतोः वसति इत्यस्य कः आशयः सः यदि अन्नं तत्र प्राप्नोति भोक्तुं किमपि प्राप्नोति इति कारणेन कुत्रापि निवसति इत्यर्थः तस्य आशयः एवमस्ति हेतुत्वे द्योत्ये इति अस्ति तत्र यदा अन्नस्य हेतोः तुभ्यं नमः इति एकं तद्भिन्नमस्ति प्रत्युदाहरणमस्ति हेतौ द्योति तत्र अस्तु अत्र अधिकविवरणम् अहं विवरणं करिष्यामि अनन्तरम् अत्र अन्नस्य हेतोः वसति इत्यत्र पश्यतु भवन्तः हेतोः इति शब्दस्य हेतुशब्दस्य प्रयोगः अस्ति अत्र इति हेतु इति शब्दः वस्तुतः वासस्य हेतुः किमस्ति अन्नमस्ति वासस्य हेतुः अन्नं तर्हि तदेव पूर्णरूपेण दर्शयति तत्र एतदेव वयं पूर्वं तत्र पठितवन्तः कुत्र यदा वयम् अन्नेन वसति इति तत्र पठितवन्तः अन्नेन वसति इति तृतीया यदि हेतुविवक्षा भवति चेत् हेतुशब्दस्य प्रयोगः न भवति चेत् तत्र किं भवति अध्ययनेन वसति इति उदाहरणं वयं दृष्टवन्तः तत्र अध्ययनहेतोः वसति इत्यर्थः तत्र किमस्ति हेतुप्रयोगः नास्ति हेतुशब्दस्य प्रयोगः नास्ति अत्र एवमस्ति हेतुशब्दस्य प्रयोगेण हेतुं दर्शयति हेतुशब्दस्य प्रयोगेण सह हेतुं दर्शयति अत्र हेतु अन्नं हेतुशब्दस्य प्रयोगः अपि अस्ति तादृशसन्दर्भे हेतुवाचकशब्दात् तत्र किं भवति तत्र हेतौ द्योत्ये षष्ठी स्यात् अत्र हेतुवाचकशब्दः अस्ति हेतु इति शब्दः अस्ति तस्मात् षष्ठी विभक्ति भवति तदेव अन्नस्य हेतोः वसति इति अस्ति तत्र यदि हेतुशब्दस्य प्रयोगः नास्ति तर्हि तत्र अन्नेन वसति इति हेतौ इति सूत्रेण अन्नेन वसति इति तत्र उदाहरणं भवति अत्र तथा नास्ति अत्र हेतुशब्दस्य प्रयोगः अस्ति हेतुशब्दस्य प्रयोगः अपि अस्ति हेतु अपि अस्ति हेतु अन्नं हेतुशब्दः अपि प्रयुक्तः तर्हि तादृशसन्दर्भे हेतुशब्दात् षष्ठी विभक्ति भवति इति सूत्रस्य अर्थः अन्नस्य हेतोः वसति इति अस्ति तत्र एतदेव तत्र काशिकायां पश्यतु हेतुशब्दस्य प्रयोगे हेतौ द्योत्ये षष्ठी विभक्तिः भवति इति हेतौ द्योत्ये हेतु अत्र द्योतितमस्ति अन्नम् इति हेतु तत्र द्योतितमस्ति अनन्तरं हेतुशब्दस्य प्रयोगः अपि अस्ति तर्हि तस्मात् हेतुशब्दात् षष्ठी विभक्ति भवति इत्यर्थः अत्र एतदेव
अत्र सिद्धान्तकौमुद्यामपि एतदेव उक्तं हेतुशब्दप्रयोगे हेतौ द्योत्ये षष्ठी स्यात् इति समानार्थः भवति। तत्र अन्नस्य हेतोः वसति इत्यर्थः। अन्नस्य हेतोः वसति इत्युक्ते अन्नं तत्र वासस्य हेतुः, अर्थात् भोजनं प्राप्नोति इति कृत्वा कोऽपि कुत्रापि निवसति इत्यर्थः तस्य आशयः। तत्र यदि तत्र वस्तुतः एतं सूत्रं हेतौ इति सूत्रस्य अपवादसूत्रमस्ति। हेतौ इति सूत्रस्य अपवादसूत्रमस्ति एतत्। तत्र अन्नस्य समानाधिकरणमस्ति इति कृत्वा अन्नशब्दादपि तत्र षष्ठी विभक्ति। हेतोः इति षष्ठी विभक्ति मूलतः सूत्रेण विधीयते। मूलतः सूत्रेण हेतौ इति शब्दात् षष्ठी विभक्ति तत्र हेतोः इति, तेन सह तस्य किं भवति समानाधिकरणम् इति कृत्वा अन्नस्य इति तस्यापि षष्ठी विभक्ति भवति। अन्नस्य हेतोः वसति इत्यर्थः। अन्नस्य हेतोः इति समानाधिकरणमस्ति, हेतोः इति अन्नस्य इति च, तस्मात् तत्रापि षष्ठी विभक्ति इति। हेतौ इति सूत्रस्य तत्र किं भवति, हेतौ इति सूत्रस्य अपवादसूत्रमस्ति एतत्। पश्यतु अत्र किञ्चित् विवरणमस्ति। तत्र हेतौ इति अनुवर्तते, हेतौ द्योत्ये इति हेतुत्वे द्योत्ये इत्यर्थः। हेतुवाचकात् षष्ठी इति फलितम्, अर्थात् हेतौ इति तृतीयां बाधित्वा षष्ठी, एतत् सर्वं मया उक्तम्। अर्थात् इदं सूत्रं हेतौ इति सूत्रस्य अपवादः, तदेव हेतौ इति तृतीयां बाधित्वा, हेतौ इति सूत्रेण तृतीया विभक्ति भवितुमर्हति, तां तृतीयां बाधित्वा षष्ठी भवति। तर्हि हेतुप्रयोगे इति किमर्थं तत्र इति प्रश्नः। तर्हि उक्तं तत्र अन्यथा किं भवति, हेतुशब्दस्य प्रयोगः नास्ति चेत् अन्नेन वसति इत्येव प्रयोगः भवति। साक्षात् हेतुशब्दस्य प्रयोगः यदि नास्ति तर्हि कथं भवति, तत्र हेत्वर्थे हेतुं सूचयति चेत् यदा दण्डेन घटः इव अन्येन वसति इति तत्र वाक्यं भवति। हेतौ द्योत्ये किं भवति इति, अन्यस्य हेतोः तुभ्यं नमः इति। अत्र युष्मशब्दः न भवति, तत्र हेतौ द्योत्ये। अस्तु तत् त्यजतु, तत्र इदानीं तावत् न गन्तव्यम्, एतावत् पर्याप्तम्। इदानीं पुनरेकवारं पश्यामः। षष्ठी हेतुप्रयोगे हेतुशब्दप्रयोगे हेतौ द्योत्ये षष्ठी स्यात् अन्नस्य हेतोः वसति इति एतस्य उदाहरणम्। एतावदेव तस्य विवरणमस्ति। इतोपि एकं सूत्रं पश्यामः। सर्वनाम्नः तृतीया च, सरलं सूत्रमस्ति। सर्वनाम्नः तृतीया च इति अग्रिमं सूत्रम्। सर्वनाम्नः तृतीया च इति त्रिपदं सूत्रं। सर्वनाम्नः तृतीया च, सर्वनाम्नः प्रयोगे, सर्वनाम्नः हेतुशब्दप्रयोगे हेतौ द्योत्ये तृतीया विभक्तिः भवति षष्ठी च। अत्र तृतीया विभक्तिरपि भवति, षष्ठी विभक्तिरपि भवति। कस्य प्रयोगे, सर्वनाम्नः अनन्तरं हेतुशब्दस्य च प्रयोगे। तत्र पश्यतु, पूर्वसूत्रात् हेतुप्रयोगे इति अनुवर्तते, हेतुप्रयोगे इति अनुवर्तते। अनन्तरं हेतौ इति सूत्रम् अनुवर्तते, षष्ठी पूर्णसूत्रम् अनुवर्तते, षष्ठी हेतुप्रयोगे इति पूर्णं सूत्रम् अनुवर्तते। षष्ठी हेतुप्रयोगे हेतौ। सर्वनाम्नः हेतुशब्दस्य च प्रयोगे इत्युक्ते तत्र पूर्वसूत्रे केवलं हेतुशब्दस्य प्रयोगः उक्तः अस्ति, हेतौ द्योत्ये। अत्र तथा नास्ति, अत्र किं किं हेतुशब्दस्य प्रयोगः अपि भवति, तेन सह सर्वनाम्नः प्रयोगः भवति चेत् तत्र यदा उदाहरणाय केन हेतुना, कस्य हेतोः इति उदाहरणं, तत्र पश्यतु हेतु इति शब्दः अपि अस्ति, तेन सह सर्वनामशब्दः अपि अस्ति। केन हेतुना, एतत् उदाहरणं पश्यामः। पश्यतु,
केन इति सर्वनामशब्दः इति भवति। केन हेतुना वसति वसति इति अस्ति। एतदेव तत्र किं भवति, षष्ठी विभक्ति भवति चेत् कस्य कस्य हेतोः वसति इत्यपि भवति। अत्र वैशिष्ट्यं नाम हेतुशब्दस्य प्रयोगः अस्ति, तेन सह सर्वनाम्नः प्रयोगः अपि अस्ति। सर्वनामशब्दः अस्ति, किं शब्दः, तत्र सर्वनामशब्दः अस्ति, तत्र केन इति, तस्मात् हेतुना इति तृतीया अपि भवति, षष्ठी च भवति इति सूत्रस्य अर्थः। तदेव तत्र उक्तं, पश्यन्तु, सर्वनाम्नः तृतीया च। सर्वनाम्नः हेतुशब्दप्रयोगे हेतौ द्योत्ये तृतीया विभक्तिर्भवति, षष्ठी च इति। पूर्वेण षष्ट्यामेव प्राप्तायाम् इदम् उच्यते। अत्र सर्वनामशब्दस्य प्रयोगः अस्ति। अन्नम् अन्नम् इत्यादिषु नामरूपमस्ति, तत्र तु केवलं षष्ठी एव भवति। परन्तु हेतुशब्दस्य पूर्वं यदि सर्वनामशब्दं भवति तर्हि किं भवति, षष्ठी विभक्तौ अपि प्रयोगः भवति, तृतीया विभक्तौ अपि प्रयोगः भवति। तर्हि केन हेतुना वसति, कस्य हेतोः वसति, येन हेतुना वसति, यस्य हेतोः वसति, येन यस्य, तेन हेतुना वसति, तस्य हेतोः वसति इति सर्वेषामपि सर्वनाम शब्दानां प्रयोगे तत्र एवं भवति इत्यर्थः। पुनः एकं वार्तिकं, तत्र निमित्तपर्याय प्रयोगे सर्वासां प्रायदर्शनम् इति। तत्र निमित्त शब्दः यदि भवति, निमित्तपर्याय प्रयोगे इति कथं, हेतु इत्यस्य पर्याय शब्दः अस्ति निमित्तम्। हेतु इत्यस्य पर्याय शब्दः अस्ति खलु निमित्तम्। तर्हि हेतौ इत्यस्य स्थाने तत्र तस्य पर्यायरूपेण निमित्तशब्दस्य प्रयोगं करोति, अनन्तरं तेन सह सर्वनामशब्दः अपि भवति चेत् प्रायेण तत्र किमुक्तं, सर्वासां प्रायदर्शनं। सर्वासां प्रायदर्शनम् इत्युक्ते सर्वासामपि विभक्तीनां प्रायदर्शनम् इत्युक्ते तत्र तस्य प्रयोगः सर्वासु विभक्तिषु भवति इति। किं निमित्तं वसति, केन निमित्तेन वसति, कस्मै निमित्ताय वसति, कस्मात् निमित्ताद् वसति, कस्य निमित्तस्य वसति, कस्मिन् निमित्ते वसति इति तत्र सर्वासामपि विभक्तीनां प्रयोगः भवति। कस्य शब्दस्य प्रयोगे, निमित्तशब्दस्य प्रयोगे। सर्वनामशब्दः हेतुपर्याय निमित्तशब्दस्य प्रयोगे तत्र किं भवति, सर्वासामपि विभक्तीनां तत्र प्रयोगः भवति इति अस्ति तत्र। तदेव अत्र पश्यतु, निमित्तपर्याय प्रयोगे सर्वासां प्रायदर्शनम् इति अस्ति। तत्र विवरणं दत्तं स्यात्। पश्यतु, निमित्तपर्यायाणां प्रयोगे तेभ्यः तत्समानाधिकरणेभ्यश्च सर्वासां विभक्तीनां प्रायेण प्रयोगः भवति इत्यर्थः। प्रायेण प्रयोगः भवति बहुशः इति वार्तिकस्य अर्थः। निमित्तपर्यायाणां प्रयोगे तेभ्यः तत्समानाधिकरणेभ्यश्च, तेभ्यः शब्देभ्यः तत्समानाधिकरणशब्देभ्यः च सर्वासां विभक्तीनां प्रायेण प्रयोगः भवति इत्यर्थः। तत्र एवमस्ति, किं किमस्ति तत्र, किं निमित्तं वसति, केन निमित्तेन, कस्मै निमित्ताय इत्यादि। एवं निमित्तपर्यायस्य अपरमस्ति कारणं। कारणमपि निमित्तपर्यायशब्दः। कारणं, किं कारणम् इति भवति, को हेतुः इति भवति, किं प्रयोजनम् इति भवति। एतत् सर्वं तस्य पर्यायशब्दाः। तर्हि तेषां सर्वेषामपि प्रयोगे तत्र सर्वविभक्तीनामपि प्रयोगं पश्यतु। तत्र
एवं किं कारणं, को हेतुः, किं प्रयोजनम् इत्यादि। प्रायग्रहणात् असर्वनाम्नः प्रथमा द्वितीये न स्तः। तत्र प्रायग्रहणमस्ति। प्रायग्रहणमस्ति इति कृत्वा तत्र किं ज्ञातव्यम्? असर्वनाम्नः, यत्र सर्वनामप्रयोगः नास्ति तत्र किमस्ति? प्रथमा द्वितीये न स्तः। तत्र सर्वनाम भिन्न, सर्वनाम इतरशब्दानां प्रयोगे किमर्थं? सूत्रे वार्तिके प्रायग्रहणं कृतं, प्रायेण बहुशः इति उक्तं। तस्य एवम् अर्थः किम्? असर्वनाम्नः, सर्वनामशब्दात् भिन्नशब्दानां नामरूपाणां प्रयोगे प्रथमा द्वितीये न स्तः। प्रथमा विभक्तौ अपि प्रयोगः न भवति, द्वितीया विभक्तौ अपि न प्रयोगः भवति, तृतीयातः आरभ्य भवति। ज्ञानेन निमित्तेन हरिः सेव्यः, ज्ञानाय निमित्ताय हरिः सेव्यः, तदनन्तरं ज्ञानात् निमित्ताद् हरिः सेव्यः, ज्ञानस्य निमित्तस्य हरिः सेव्यः, ज्ञाने निमित्ते हरिः सेव्यः इति प्रथमा अनन्तरं द्वितीया इति विभक्तिद्वयं विहाय अन्यासु विभक्तिषु प्रयोगः भवति। कस्य प्रयोगे? निमित्तपर्यायः, तेन सह नामरूपाणां प्रयोगे। सर्वनामशब्दानां प्रयोगे प्रायेण सप्तसु विभक्तिषु अपि प्रयोगः भवति इत्यर्थः। इति एतस्य विवरणं तावदेव अस्ति। विवरणं दीर्घमस्ति परन्तु विषयः सरलः, सामान्यः विषयः एषः। अनन्तरं वयम् एतस्य प्रयोगमपि सामान्यतया अस्माकं प्रयोगेषु तद्भवत्येव। तेन नवीनविषयः नास्ति अत्र। दीर्घमस्ति परन्तु सरलमस्ति। अस्तु नाम इदानीं वयम् अत्र अद्यतनवर्गं समापयामः। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।